ओम श्री साईनाथाय नमः। ओम श्री कालिकाय नमः। गरुड़ पुराण 16वां अध्याय संस्कृत में। माया तृष्णा प्रज्ञा एवं मोक्ष मार्ग का विशद वर्णन। गरुड़वाच श्रुता मया दया सिंधो याज्ञाना जीव संस्कृति अधुना श्रोतुमिच्छामि मोक्षोपायं सनातनं भगवन् देवदेवेश शरणागत वत्सल असारे घोर संसारे सर्व दुःख मलीयसे नानाविध शरीरस्था ह्यानन्ता जीवराशय जायन्ते च म्रियन्ते च तेषामन्तो न विद्यते सदा दुःखातुरा एव न सुखी विद्यते क्वचित् केनोपायेन मोक्षेश मुच्यन्ते वद मे प्रभो। श्री भगवान वाच शृणुताच्च प्रवक्ष्यामि यन्मां त्वं परिपृच्छसि यस्य श्रवणमात्रेण संसारात् मुच्यते नरः अस्ति देव परब्रह्म स्वरूपी निष्कलः शिव सर्वज्ञ सर्वकर्ता च सर्वेषु निर्मलोऽद्वयः स्वयं ज्योतिरनाद्यन्तो निर्विकार परात्पर निर्गुण सच्चिदानन्दस्तदंशा जीवसंज्ञक अनाद्य विद्योपहता यथाग्नौ विस्फुलिङ्गिका देहाद्युपाधि संभिन्नास्ते कर्मभिरनादिभिः सुख दुःख प्रदय पुण्य पाप रूपै नियंत्रिता तत्तज्जातियुतं देह मायुर्भोगं च कर्मजं प्रतिजन्म प्रपद्यन्ते येषामपि परं पुनः सुसूक्ष्मलिङ्गशारीर मामोक्षादक्षरं खग स्थावरा कृमयश्चाब्जा परीक्षण पशवो नरा धार्मिकास्त्रिदशास्तद्वन्मोक्षिणश्च यथाक्रमं चतुर्विधशरीराणि धृत्वा मुक्त्वा सहस्रशः सुकृतान् मानवो भूत्वा ज्ञानी चेन्मोक्षमाप्नुयात् तिर्यक्त्वं तमसा जन्तुर्वासनानुगतो बुधः मातुर्लब्ध्वा पुनर्जन्म म्रियते च पुनः पुनः चतुरशीतिलक्षेषु शरीरेषु शरीरिणां न मानुषं विनायन्यत्र तत्त्वज्ञानं तु लभ्यते अत्र जन्म सहस्राणां सहस्रैरपि कोटिभिः कदाचिल्लभते जन्तुर्मानुष्यं पुण्यसञ्चयात् सोपानभूतमोक्षस्य मानुष्यं प्राप्य दुर्लभं यस्तारयति नात्मानं तस्मात् पापतरोऽत्र कः नरः प्राप्योत्तमं जन्म लब्ध्वा चेन्द्रियसौष्ठवं न वेत्यात्महितं यस्तु स भवेत् ब्रह्मघातकः विना देहेन कस्यापि पुरुषार्थेन विद्यते तस्मादेहं धनुं रक्षेत् पुण्यकर्माणि साधयेत् रक्षयेत् सर्वदात्मानमात्मा सर्वस्य भाजनं रक्षणे यत्नमत्तिष्ठेत् जीवन भद्राणि पश्यति पुनर्ग्रामः पुनः क्षेत्रं पुनर्वित्तं पुनर्गृहं पुनः शुभाशुभं कर्म न शरीरं पुनः पुनः सारा हि लोकेषु भवेत् त्रिलोकी द्वीपेषु सर्वेषु च जम्बुकाख्यं देशेषु सर्वेष्वपि देवदेश जीवेषु सर्वेषु मनुष्य एव तत्नोपितं स्याद्धर्मार्थं धर्मो ज्ञानार्थमेव च ज्ञानं तु ध्यानं योगार्थमचिरात् प्रविमुच्यते आत्मैव यदि नात्मानमहितेभ्यो निवारयेत् कोऽन्यो हितकारस्तस्मादात्मानं तारयिष्यति इहैव नरकव्याधेश्चिकित्सां न करोति यः गत्वा निरौषधं देशं व्याधिस्थः किं करिष्यति व्याघ्रीवास्ते जराचायुर्याति भिन्नघटाम्बुवत् निघ्नन्ति रिपुवद्रोगास्तस्मात् श्रेयसमभ्यसेत् यावनाश्रयते दुःखं यावनायान्ति चापद यावन्नेन्द्रियवैकल्यं तावत् श्रेयसमभ्यसेत् यावतिष्ठति देहोऽयं तावत् तत्त्वं समभ्यसेत् सन्दीप्ते कोऽनुभवने कूपं खनति दुर्मति
कालो न ज्ञायते नानाकार्यै संसारसम्भवै सुखं दुःखं जनो हन्त न वेत्ति हितमात्मनः जातानार्तान्मृतानात्पदग्रस्तान् दृष्ट्वा च दुःखितान् लोको मोहसुरां पीत्वा न बिभेति कदाचन सम्पद स्वप्नसङ्काशा यौवनं कुसुमोपमं तडिच्च फलमायुष्वं कस्य स्याज्जानतो धृति शतं जीवितमत्यल्पं निद्रालस्यस्तदर्धकम् बाल्यरोगजरादुःखैरल्पं तदपि निष्फलं प्रारब्धव्ये निरुद्योगो जागर्तव्ये प्रसुप्तक विश्वस्तव्यो भयस्थाने हानरः को न हन्यते तोयफेन समे देहे जीवेनाक्रम्य संस्थिते अनित्यप्रियसंवासे कथं तिष्ठति निर्भय अहिते हितसंज्ञः स्यात् ध्रुवे ध्रुवसंज्ञक अनर्थे चार्थविज्ञान स्वमर्थं यो न वेत्ति स पश्यन्नपि प्रस्खलति शृण्वन्नपि न बुध्यति पठन्नपि न जानाति देवमायाविमोहितः सन्निमज्जगदिदं गम्भीरे कालसागरे मृत्युरोगजराग्राहेर्न कश्चिदपि बुध्यते प्रतिक्षणमयं कालः क्षीयमाणो न लभ्यते आमकुम्भ इवाम्भस्थो विशीर्णो न विभाव्यते युज्यते वेष्टनं वायोरोकाशस्य च खण्डनं रथनं च तरङ्गाणामास्थानायुषि युज्यते पृथिवी दह्यते येन मेरुश्चापि विशीर्यते शुष्यते सागरज्जलं शरीरस्य च का कथा अपत्यं मे कलत्रं मे धनं मे बान्धवाश्च मे जलपन्तमिति मर्त्याजं हन्ति कालवृको बलात् इदं कृताकृतं कार्यमिदमन्यत् कृताकृतम् एवमिहासमायुक्तं कृतान्तः कुरुते वशं श्वः कार्यमद्य कुर्वीत पूर्वाणि चापराह्णिकं न हि मृत्यु प्रतीक्षेत कृतं वाप्यथवा कृतं जरादर्शितपन्थानं प्रचण्डव्याधिसैनिकं मृत्युशत्रुमधिष्ठोऽसि त्रातारं किं न पश्यसि तृष्णासूची विनिर्भिन्नं सिक्तं विषयसर्पिषा रागद्वेषानलेपक्वं मृत्युरश्नाति मानवं बालांश्च यौवनस्थांश्च वृद्धान् गर्भगतानपि सर्वानाविशते मृत्युरेवं भूतमिदं जगत् स्वदेहमपि जीवोऽयं मुक्त्वा याति यमालयं स्त्रीमातृपितृपुत्रादिसम्बन्धकेन हेतुना दुःखमूलं हि संसार स यस्यास्ति स दुःखितः तस्य त्यागः कृतो येन स सुखी न परः क्वचित् प्रभवं सर्वदुःखानामालयं सकलापदाम् आश्रयं सर्वपापानां संसारां वर्जयेत् क्षणात् लौहादारुमयैः पाशैः पुमान् बुद्धो विमुच्यते पुत्रदारमयैः पाशैर्मुच्यते न कदाचन यावन्तः कुरुते जन्तु सम्बन्धान् मनसः प्रियान् तावन्तोऽस्य निखन्यन्ते हृदये शोकशङ्कव वञ्चिताशेषविषयैर्नित्यं लोको विनाशितः आहन्त विषयाहयारेर्देहस्थेन्द्रियतस्करैः मांसलुब्धो यथा मत्स्यो लोहशङ्कुं न पश्यति सुखलुब्धस्तथा देही यमबाधां न पश्यति हिताहितं न जानन्तो नित्यमुन्मार्गगामिनः कुक्षिपूरणनिष्ठाये तेन रानारकाः खगः निद्रादिमैथुनाहारा सर्वेषां प्राणिनां समा ज्ञानवान् मानवः प्रोक्तो ज्ञानहीनः पशुस्मृतः प्रभाते मलमूत्राभ्यां क्षुत्रिभ्यां मध्यगेरवौ
रात्रौ मदननिद्राभ्यां बाधयन्ते मूढमानवा स्वदेहधनदारादि निरता सर्वजन्तव जायन्ते च म्रियन्ते च हन्ताज्ञानमोहिता आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानाहुर्विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्ते त्वाहुर्मनीषिण यस्तु विज्ञानवान् भवति समनस्कः सदा शुचि स तु तत्पदमाप्नोति यस्मात् भूयो न जायते। इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु स एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहु कामरूपं दुरासदं शूरस्य धारा पिशिता दुरत्यता दुर्गं पथस्तत्कवयो वदन्ति इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानमावृत्य देहिनं तस्मात् सङ्गः सदा त्याज्य सर्वस्त्यक्तुं न शक्यते महद्भिः सह कर्तव्य सन्तः सङ्गस्य भेषजं सत्सङ्गश्च विवेकश्च निर्मलं नयनद्वयं यस्य नास्ति नरसोऽन्धः कथं न स्यादमार्गगः स्वस्वर्णाश्रमाश्चार निरता सर्वमानवा न जानन्ति परं धर्मं वृथा नश्यन्ति दाम्भिका क्रियाया सपरा केचित् व्रतचर्यादिसंयुता अज्ञानसंवृतात्मानः सञ्चरन्ति प्रतारका नाममात्रेण सन्तुष्टा कर्मकाण्डरता नरा मन्त्रोच्चारणहोमाद्यैर्भ्रामिता क्रतुविस्तरै एकभुक्तोपवासाद्यैर्नियमैकायशोषणै मूढा परोक्षमिच्छन्ति मम माया विमोहिता देहदण्डनमात्रेण कामुक्तिरविवेकिनां वल्मीकताडनादेव मृतः पुत्रमहोरगः जटाभाराजिनैर्युक्ता दाम्भिका वेषधारिणः रमन्ति ज्ञानिवल्लोके भ्रामयन्ति जनानपि संसारज सुखासक्तं ब्रह्मज्ञोऽस्मीति वादिनं कर्म ब्रह्मोभयभ्रष्टं तं त्वदेतन्त्यजं यथा गृहारण्यसमालोके तत्व्रीडादिगम्भरा चरन्ति गर्दभाद्याश्च विरक्तास्ते भवन्ति किम् मृद्भस्मोद्धूलनादेव मुक्ता सूर्यदिमानवा मृद्भस्मवासि नित्यं श्वासः किं मुक्तो भविष्यति तीर्णपर्णोदकाहारा सततं वनवासिनः जम्बुकाकुमृगाद्याश्च तापसास्ते भवन्ति किम् आजन्ममरणान्तं च गङ्गादितटिनी स्थिता मण्डूका मत्स्यप्रमुखा योगिनस्ते भवन्ति किम् पारावता शिलाहारा कदाचिदपि चातका न पिबन्ति महीतोऽयं रतिनस्ते भवन्ति किं तस्मादित्यादिकं कर्म लोकरञ्जनकारकं मोक्षस्य कारणं साक्षात् तत्त्वज्ञानं खगेश्वर षट्दर्शनमहाकूपे पतिता पशवः खग परमार्थं न जानन्ति पशुपाशनियन्त्रिता वेदशास्त्रार्णवे घोरे उह्यमाना इतस्ततः षटूर्मिनिग्रहग्रस्तास्तिष्ठन्ति हि कुतार्किका वेदागमपुराणज्ञ परमार्थं न वेत्ति यः विडम्बकस्य तस्यैव तत्सर्वं काकभाषितम् इदं ज्ञानमिदं ज्ञेयम् इति चिन्ता समाकुला पठन्त्यहर्निशं शास्त्रं परतत्त्वपराङ्मुखा वाक्यच्छन्दो निबन्धेन काव्यालङ्कारशोभिता चिन्तया दुःखिता मूढास्तिष्ठन्ति व्याकुलेन्द्रिया
अन्यथा परमं तत्त्वं जना क्लिश्यन्ति चान्यथा अन्यथा शास्त्रसद्भावो व्याख्यां कुर्वन्ति चान्यथा कथयन्त्युन्मनीभावं स्वयं नानुभवन्ति च अहङ्काररताः केचिदुपदेशादे वर्जिता पठन्ति वेदशास्त्राणि बोधयन्ति परस्परं न जानन्ति परं तत्त्वं दर्वीपाकरसंयथा शिरोवती पुष्पाणि गन्धं जानाति नासिका पठन्ति वेदशास्त्राणि दुर्लभो भावबोधक तत्त्वमात्मस्थमज्ञात्वा मूढशास्त्रेषु मुह्यति गोपा कुक्षिगते छागे कूपे पश्यति दुर्मतिः संसारमोहनाशाय शब्दबोधो न हि क्षमा न निर्वतेत्तिमिरं कदाचिद्दीपवार्तया प्रज्ञाहीनस्य पठनं यथान्धस्य च दर्पणम् अतः प्रज्ञावतां शास्त्रं तत्त्वज्ञानस्य लक्षणम् इदं ज्ञानमिदं ज्ञेयं सर्वं तु श्रोतुमिच्छति दिव्यमर्षसहस्रायुः शास्त्रान्तं नैव गच्छति अनेकानि च शास्त्राणि स्वल्पायुर्विघ्नकोटय तस्मात् सारं विजानीयात् क्षीरं हंस इवाम्भसि अभ्यस्य वेदशास्त्राणि तत्त्वं ज्ञात्वाथ बुद्धिमान् पालालमिव ध्यान्यार्थी सर्वशास्त्राणि सन्त्यजेत् यथामृतेन तृप्तस्य नाहारेण प्रयोजनं तत्त्वज्ञस्य तथा तार्क्ष्य न शास्त्रेण प्रयोजनं न वेदाध्ययनान्मुक्तिर्न शास्त्रपठनादपि ज्ञानादेव हि कैवल्यं नान्यथा विनतात्मज नाश्रमकारणं मुक्तेर्दर्शनानि न कारणं तथैव सर्वकर्माणि ज्ञानमेव हि कारणम् मुक्तिदा गुरुवागेका विद्या सर्वा विडम्बिका काष्ठभारसहस्रेषु योगं सञ्जीवनं परम् अद्वैतं हि शिवं प्रोक्तं क्रियाया सविवर्जितं गुरुवक्त्रेण लभ्येत नादितागमकोटिभिः आगमोक्तविवेकोत्थं द्विधा ज्ञानं प्रचक्षते शब्दब्रह्मागममयं परब्रह्म विवेकजम् अद्वैतं केचिदिच्छन्ति द्वैतमिच्छन्ति चापरे समं तत्त्वं न जानन्ति द्वैताद्वैता विवर्जितं द्विपदे बन्धमोक्षाय ममेति न ममेति च ममेति बध्यते जन्तुर्ममेति प्रमुच्यते तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तिदा आयासाया परं कर्म विद्यान्या शिल्पनैपुणम् यावत् कर्माणि दीयन्ते यावत् संसारवासना यावदिन्द्रियचापल्यं तावत् तत्त्वकथा कुतः यावद्येहाभिमानश्च ममता यावदेव हि यावत् प्रयत्नवेगोऽस्ति यावत् सङ्कल्पकल्पना यावन्नो मनसस्थैर्यं न यावच्छास्त्रचिन्तनं यावन्न गुरुकारुण्यं तावत् तत्त्वकथा कुतः तावत् तपोव्रतं तीर्थं जपहोमार्चनादिकं वेदशास्त्रागमकथा यावत् तत्त्वं न विन्दति तस्मात् सर्वप्रयत्नेन सर्वावस्थासु सर्वदा तत्त्वनिष्ठो भवेत्तार्क्ष्य यदिच्छेन्मोक्षमात्मनः धर्मज्ञानप्रसूनस्य स्वर्गमोक्षफलस्य च तापत्रयादिसन्तप्तश्छायां मोक्षतरो श्रयेत् तस्मात् ज्ञानेनात्मतत्त्वं विज्ञेयं श्रीगुरुर्मुखात् सुखेन मुच्यते जन्तुर्घोरसंसारबन्धनात् क्षिप्रं नश्यति धर्मज्ञ जलानां शरदो यथा अनेकजन्मजनितं पातकं साधुसङ्गमे तत्त्वज्ञस्यान्तिमं कृत्यं शृणु वक्ष्यामि तेऽधुना येन मोक्षमवाप्नोति ब्रह्मनिर्वाणसंज्ञकम् अन्तकाले तु पुरुष आगते गतसाध्वसच्छिन्द्याद सङ्गशस्त्रेण स्पृहां देहेन्नुये च तं गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धं
त्रिविध ब्रह्माक्षरं परं मनो यच्छेज्जितश्वासो ब्रह्मबीजमस्विस्मरन् नियच्छेद्विषयेभ्यो क्षान्मनसा बुद्धिसारथि मनः कर्म विराक्षिप्तं शुभार्थे धारयेद्धिया अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्ष्य आत्मन्याधाय निष्कले ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन् देहं स याति परमां गतिं न यत्र दाम्भिका यान्ति ज्ञानवैराग्यवर्जिता सुदीर्घस्तां गतिं यान्ति तानहं कथयामि ते निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैर्गच्छन्त्यमूढा पदमव्ययं तत् ज्ञानर्नदे सत्यजले रागद्वेषमलापहे यस्नाति मानसे तीर्थे स वै मोक्षमवाप्नुयात् प्रौढं वैराग्यमास्थाय भजते मामनन्यभाक् पूर्णदृष्टिप्रसन्नात्मा स वै मोक्षमवाप्नुयात् त्यक्त्वा गृहं च यस्तीर्थे निवसेन्मरणे नोत्सुकः प्रियते मुक्तिक्षेत्रेषु स वै मोक्षमवाप्नुयात् अयोध्या मथुरा माया काशी काञ्ची यावन्तिका पुरी द्वारावती ज्ञेया सप्तैता मोक्षदायिका इति ते कथितं तार्क्ष्य मोक्षधर्मं सनातनं ज्ञानवैराग्यसहितं श्रुत्वा मोक्षमवाप्नुयात् मोक्षं गच्छन्ति तत्त्वज्ञा धार्मिका स्वर्गतिं नरा पापिनो दुर्गतिं यान्ति संसरन्ति खगादय इत्येवं सर्वशास्त्राणां सारोद्धारो निरूपितः मया ते षोडशाध्याये किं भूय श्रोतुमिच्छसि श्रुत्वाच एवं श्रुत्वा वचो राजन् गरुडो भगवन्मुखात् कृताञ्जलिरुवाचेदं तं प्रणम्य मुहुर्मुहुः भगवन् देवदेवेश श्रावयित्वा वचोऽमृतं तारितोऽहं त्वया नाथ भवसागरतः प्रभो स्थितोऽस्मि गतसन्देह कृतार्थोऽस्मि न संशय इत्युक्त्वा गरुडस्तूष्णीं स्थित्वा ध्यानपरो भवत् स्मरणात् दुर्गतिर्हर्ता पूजनयज्ञेन सद्गतिर्दाता यः परया निजभक्त्या ददाति मुक्तिं स मां हरिः पातु।